Eyes straight. Close your eyes. Take a deep breath in and exhale. Take a deep breath in and exhale. Take a deep breath in. Hold it there. Oh. ॐ श्री गणेशाय नमः। ॐ श्री सरस्वत्यै नमः। ॐ श्री गुरुभ्यो नमः। समस्तजनकल्याणे निरतं करुणामयं नमामि चिन्मयं देवं सद्गुरुं ब्रह्मविद्वरं सद्गुरुं ब्रह्मविद्वरं यो अन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांशहस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यं प्राणान्नमो भगवते पुरुषाय तुभ्यम् ॐ नमो भगवते वासुदेवाय शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये ईश्वरः परमः कृष्णः सच्चिदानन्दविग्रहः अनादिरादिर्गोविन्दः सर्वकारणकारणम् कृष्णं नारायणं वन्दे कृष्णं वन्दे व्रजप्रियं कृष्णं द्वैपायनं वन्दे कृष्णं वन्दे वृथासुतं सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रयविनाशाय श्रीकृष्णाय वयं नुमः रमापतिपदाम्भोज परिस्फुरति मानसम् सेनापतिमहं वन्दे विश्वक्सेनं निरन्तरम् प्रह्लाद नारद पराशर पुण्डरीक व्यासम्बरीश शुक शौनक भीष्मदाल्भ्यान् रुक्माङ्गदार्जुन वसिष्ठ विभीषणादीन् पुण्यानि मान् परमभागवतान् स्मरामि ॐ नमो भगवते वासुदेवाय जन्माद्यस्य यतोऽन्वयादितरतः चार्थेष्वभिज्ञस्वरात् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः तेजो वारिमृदाय यथा विनिमयः यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि धर्मः प्रोज्झितकैतवोऽत्र परमः निर्मत्सराणां सताम् वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनम् श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यतेऽत्र कृतिभिः शुश्रूषुभिस्तत्क्षणात् निगमकल्पतरोर्गलितं फलम् शुकमुखादमृतद्रवसंयुतम् पिबत भागवतं रसमालयम् मुहुरहो रसिका भुवि भावुकाः यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरह कातरः जुहाव पुत्रेति तन्मयतया तरवोऽभिनेदुः त्वं सर्वभूतहृदयं मुनिमानतोऽस्मि यस्वानुभावमखिलश्रुतिसारमेकम् अध्यात्मदीपमतितितीर्षतां तमोऽन्धम् संसारिणां करुणयाः पुराणगुह्यम् तं व्याससूनुमुपयामि गुरुं मुनीनाम् नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत् कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः नमः पङ्कजनाभाय नमः पङ्कजमालिने नमः पङ्कजनेत्राय नमस्ते पङ्कजाङ्घ्रये यस्य भगवताख्या सर्वेषां भक्तिदा नृणां स एव करुणा सिन्धुः
बोधितात्मा गुरुर्मम तस्मै श्री वासुदेवाय धरणीसुररूपिणे गुरुवायुपुरेशाय तुभ्यं श्री गुरवे नमः शङ्खचक्रगदा पद्मधारिणे गुरुरूपिणे गुरुवायुपुरेशाय वासुदेवाय ते नमः संसारसागरे मग्नं दीनं मां करुणानिधे कर्मग्राहगृहीताङ्गं मामुद्धर भवार्णवात् श्रीमद्भागवताख्योऽयं प्रत्यक्षः कृष्ण एव हि स्वीकृतोऽसि मया नाथ मुक्त्यर्थं भवसागरे मनोरथो मदीयोऽयं सफलः सर्वथा त्वया निर्विघ्नेनैव कर्तव्यः दासोऽहं तव केशव शुकरूपप्रबोधज्ञ सर्वशास्त्रविशारद एतत्कथा प्रकाशेन मदज्ञानं विनाशय पीताम्बरङ्कर विराजितचक्रशङ्खं कौमोदकी सरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि वातालयेशमनिशं हृदि भावयामि. Pranams to the Lord. Pranams to all the Mahatmas in tonight's Srimad Bhagavad Mahapuran session. We are in third canto and we have finished first 19 chapters. We have begun on 20th chapter and finished first 21 verses. Tonight we are going to continue from verse number 22. All of you are going to chant, so we just take one and leave it. Rajamma, we'll start first with you from verse 22. देवताः प्रभयायाय देवताः प्रभयायाय दिव्यन् we should give visarga. देवताः प्रभयायायाः देवताः प्रभयायायाः दिव्यन् प्रमुखतो सृजत् दिव्यन् प्रमुखतो सृजत् ते अहार्षुर्देवयन्तः ते अहर्षुर्देवयन्तः दृष्टान्तां प्रभामहः विसृष्टान्तां प्रभामहः देवो देवान् जघनतः देवो देवान् जघनतः सृजति स्माति लोलुपान् सृजति स्मातिलोलुपान् तेन लोलुपतया तयेन लोलुपतया एकलकार तेन लोलुपतया तयेन लोलुपतया मैथुनायाभिपेदिरे मैथुनायाभिपेदिरे ततो हसन् स भगवान् ततो हसन् स भगवान् असुरैर्निरपत्रपैः असुरैर्निरपत्रपैः अन्वीयमानस्तरसा अन्वीयमानस्तरसा क्रुद्धो भीतः परापतत् क्रुद्धो भीतः परापतत् स उपव्रज्य वरदम् स उपव्रज्य वरदम् प्रपन्नार्तिहरं हरिम् प्रपन्नार्तिहरं हरिम् अनुग्रहाय भक्तानाम् अनुग्रहाय भक्तानाम् अनुरूपात्मदर्शनम् अनुरूपात्मदर्शनम् पाहि मां परमात्मंस्ते पाहि मां परमात्मंस्ते परमात्मंस्ते प्रेषणेनासृजं प्रजाः प्रेषणेनासृजं प्रजाः ता इमायभितुं पापाः तायिमां यभितुं पापाः
उपाक्रामन्ति मां प्रभो उपाक्रामन्ति मां प्रभो त्वमेकः किल लोकानां त्वमेकः किल लोकानां क्लिष्टानां क्लेशनाशनः क्लिष्टानां क्लेशनाशनः त्वमेकः क्लेशदस्तेषाम् त्वमेकः क्लेशदस्तेषाम् अनासन्नपदां तव अनासन्नपदां तव यस् देवो देवान् जघनतः सृजति स्मातिलोलुपान् लोलुपतया मैथुनायभिपेदिरे. Shall I start from 22nd, no? Or 23rd? 22nd Oh, sorry. देवता Okay, I'm देवता sorry. देवतः प्रभयायाः दिव्यन् प्रमुखतो सृजत् ते अहर्षुर्देवयन्तः विसृष्टान्तां प्रभामहः देवो देवान् जघनतः सृजति स्मातिलोलुपान् तयेनं लोलुपतया मैथुनायाभिपेदिरे ततो हसन् स भगवान् असुरैर्निरपत्रपैः अन्वीयामानस्तरसा क्रुद्धो भीतः परापतत् स उपव्यज्य वरदं प्रपन्नार्तिहरं हरिम् अनुग्रहाय भक्तानाम् अनुरूपात्मदर्शनम् पाहि मां परमात्मांस्ते प्रेषणेनासृजं प्रजाः तायि मां यभितुं पापा उपाक्रामन्ति मां प्रभो त्वमेकः किल लोकानां क्लिष्टानां क्लेशनाशनः त्वमेकः क्लेशदस्तेषाम् अनासन्नपदान्तव. Thank you, Rajama. Shining with glory, he created before all others the divinities that have the element of sattva or goodness predominant in them. When Brahma dropped the effulgent form, which now figured as daytime, the gods sportfully took possession of it. The glorious Brahma evolved from his hinder part, the demons who are excessively fond of women. Being very lustful, they came up to him for copulation. The worshipful Brahma first laughed, but finding the shameless Asuras close upon him, he grew indignant and ran out of fear in great haste. He approached Srihari, the bestower of boons, who dispels the agony of those running up to him for succor, and who, in order to show his grace to his devotees, reveals himself in a form answering their conception. Protect me, O Supreme Spirit. I created these beings as directed by you, but these sinful creatures are out to copulate with me, my Lord. You are the only one capable of ending the affliction of distressed people, as also the one inflicting agony on those who never resort to your feet for protection. देवता प्रभयायाः दिव्यन्त्रमुखतो सृजत् ते अहर्षुर्देवयन्तः विसृष्टान्तां प्रभामहः देवो देवान् जघनतः सृजति स्मातिलोलुपान् तेन लोलुपतया मैथुनायाभिपेदिरे ततो हसन् स भगवान् असुरैर्निरपत्रपैः अन्वीयमानस्तरसा क्रुद्धो भीतः परापतत् सौपव्रज वरदं प्रपन्नार्तिहरं हरिम् अनुग्रहाय भक्तानाम् अनुरूपात्मदर्शनं पाहि मां परमात्मंस्ते प्रेषणेनासृजं प्रजाः तायि मायभितुं पापाः उपाक्रामन्ति मां प्रभो त्वमेकः किल लोकानां क्लिष्टानां क्लेशनाशनः
त्वमेकः क्लेशदस्तेषाम् अनासन्नपदान्तव. Next 6 verses, Padmaji. Sovadharyasya karpanyam सोऽवधार्यास्य कार्पण्यम् viviktadhyatmadarshanaः विविक्ताध्यात्मदर्शनः विमुञ्चात्मतनुं घोराम् विमुञ्चात्मतनुं घोरा घोराम् घोराम् इत्युक्तो विमुमोचः. इत्युक्तो विमुमोचः. Do this one line. सोऽवधार्यास्य कार्पण्यम् विविक्ताध्यात्मदर्शनः विमुञ्चात्मतनुं घोरात् इत्युक्तो विमुञ्चात्मतनुं घोराम् इत्युक्तो विमुमोचः. The Lord, who can distinctly see the mind of others, perceived Brahma's distress and said to him, "Cast off this impure body of yours, impure because it has produced the libidinous asuras and excited their passion." Thus commanded by the Lord, he dropped it. Sovadharyasya karpanyam viviktadhyatmadarshanah vimunchatmatanam ghoram ityukto vimumochah tang ताङ्क्वण्णच्चरणां भोजाम् ताङ्क्वन्नचरणां भोजाम् मदविह्वललोचनाम् मदविह्वललोचनाम् काञ्चीकलापविलसत्. Third ending. काञ्चीकलापविलसत् दुकूलच्छन्नरोधसम् दुकूलच्छन्नरोधसम् अन्योनश्लेषयोत्तुङ्ग निरन्तरपयोधराम् अन्योन्यश्लेषयोत्तुङ्गनिरन्तरपयोधराम् सुनासां सुद्विजां स्निग्धहासलीलावलोकनाम् सुनासां सुद्विजां स्निग्धहासलीलावलोकनाम्. Tune, okay, maintain the tune. Next set. Guhantim व्रीडयात्मानम् गुहन्ति व्रीडया नीलालकवरूथिनीम् नीलालकवरूथिनीम् उपलभ्यासुराधर्म उपलभ्यासुराधर्म सर्वे सम्मुमुहुः स्त्रियम् सर्वे सम्मुमुहुः स्त्रियम् अहो रूपमहो धैर्यम् अहो रूपमहो धैर्यम् अहो अस्या नवं वयः अहो अस्या नवं वयः मध्ये कामयमानानाम् मध्ये कामयमानानाम् अकामेव विसर्पति. अकामेव विसर्पति. One more verse you do. वितर्कयन्तो बहुधा वितर्कयन्तो बहुधा तां सन्ध्यां प्रमदाकृतिम् तां सन्ध्यां प्रमदाकृतिम् अभिसम्भाव्य विश्रम्भात् अभिसम्भाव्य विश्रम्भात् पर्यपृच्छन् कुमेधसः पर्यपृच्छन् कुमेधसः अन्योन्यश्लेषयोत्तुङ्गनिरन्तरपयोधराम् सुनासां सुद्विजां स्निग्धहासलीलावलोकनाम् गुहन्तीं व्रीडयात्मानं नीलालकवरूथिनीम्
उपलभ्यासुरा धर्म सर्वे सम्मुहुः स्त्रियम् अहो रूपमहो धैर्यमहो अहो रूपमहो धैर्यम् अहो अस्या नवो वयः मध्ये कामयामानानां कामेव विसर्पति अकामेव मध्ये कामयामानानाम् अकामेव विसर्पति वितर्कयन्तो बहुधा तां सन्ध्यां प्रमदाकृतिम् अभिसम्भाव्य विश्रम्भाः विश्रम्भात् अभिसम्भाव्य विश्रम्भात् पर्यपृच्छन् कुमेधसः. Thank you, Padmaji. The body thus shuffled off by Brahma took the form of the evening twilight, when the day and night meet, and which kindles passion. The Asuras, who are passionate by nature, dominated as they are by the element of Rajas, took it for a damsel, whose lotus feet resounded with the tinkling of anklets, whose eyes were wild with intoxication, and whose hips were covered by fine cloth, over which shone a girdle. Her breasts were projecting upwards because of their clinging to each other, and were too contiguous to admit of any intervening space. She had shapely nose and beautiful rows of teeth. Nay, a lovely smile played on her lips, and she cast a sportful glance at the Asuras. Adorned with dark tresses, she was hiding herself as it were out of shyness. Perceiving that girl, O Vidura, an incarnation of Dharma, the good virtue, the Asuras were all infatuated with love. Oh, what a beauty! What a rare self-control! What a budding youth! In the midst of us all, who are passionately longing for her, she is moving about like one absolutely free from passion. Indulging in the speculations of various kinds about the evening twilight that appeared to them as endowed with the form of a young woman, the Asuras of wicked mind treated her with respect and fondly asked her, Tang Kvanacharanam Bhojam Madavivvalalochanam Kanchi Kalapavilasat Tukulachannarodhasam Anyonya Sleshayotunga निरन्तरपयोधरां सुनासां सुद्विजां स्निग्धहासलीलावलोकनां गूहन्तीं व्रीडयात्मानं नीलालकवरूथिनीम् उपलभ्यासुरा धर्म सर्वे सम्मुमुहुः स्त्रियम् अहो रूपमहो धैर्यम् अहो अस्या नवं वयः मध्ये कामयमानानाम् अकामेव विसर्पति वितर्कयन्तो बहुधा तां सन्ध्यां प्रमदाकृतिम् अभिसम्भाव्य विश्रम्भात् पर्यपृच्छन् कुमेधसः. ललितम कासिकस्यासिरम्भोरु कासिकस्यासिरम्भोरु को वार्थस्तेऽत्र भामिनी को वाथस्तेऽत्र भामिनि रूपद्रविणपण्येन रूपद्रविणपन्येन दुर्भागान्नो विबाधसे दुर्भागान्नो विबाधसे या वा काचित्त्वमबले या वा काचित्त्वमबले दिष्ट्या सन्दर्शनं तव दिष्ट्या सन्दर्शनं तव उत्सुनोषि क्षमाणानाम् सुनोक्षि क्षमाणानाम् कन्दुकक्रीडया मनः कन्दुकक्रीडया मनः नैकत्र ते जयति शालिनि पादपद्मम् नैकत्र ते जयति शालिनि पादपद्मम् घ्नन्त्या मुहुः करतलेन पतत्पतङ्गम् घ्नन्त्या मुहुः करतलेन पतत्पतङ्गम्
मध्यं विषीदति बृहत्स्तनभारभीतम् मध्यं विषीदति बृहत्स्तनभारभीतम् शान्तेव दृष्टिरमलासु शिखासमूहः शान्तेव दृष्टिरमलाशु शिखा समूहः इति सायन्तनीं सन्ध्याम् इति सायन्तनीं सन्ध्याम् असुराः प्रमदायतीम् असुराः प्रमदायतीम् प्रलोभयन्तीं जगृहुः प्रलोभयन्तीं जगृहुः मत्वा मूढधियस्त्रियम् मत्वा मूढधियः स्त्रियम् कासिकस्यासिरम्भोरु को वार्थस्तेऽत्र भामिनी रूपद्रविणपन्येन दुर्भागान्नो विबाधसे या वा काचित्त्वमबले दिष्ट्या सन्दर्शनं तव उत्सुनोषि क्षमाणान्नां कन्दुकक्रीडया मनः नैकत्र ते जयति शालिनि पादपद्मम् घ्नन्त्या मुहुः करतलेन पतत्पतङ्गम् मध्यं विषीदति बृहत्स्तनभारभीतम् शान्तेव दृष्टिरमलासु शिखा समूहुः मूहः इति सायन्तनीं साध्याम् असुराः प्रमदा सन्ध्याम् इति सायन्तनीं सन्ध्याम् असुराः प्रमदायति प्रलोभयन्तीं जगृहुः मत्वा मूढधियः स्त्रियम्. Who are you by birth? Whose daughter may you be, O pretty one, literally having thighs smooth and tapering like the stem of a plantain tree? And what can be the object of your coming over here, O proud damsel? Why do you tantalize us, luckless as we are, with the priceless commodity of your beauty? Whosoever you may be, O tender girl, we are fortunate in having been able to see you. While playing with a ball, you agitate the mind of the onlookers on. When you strike the bouncing ball against the ground with your hand again and again, O praiseworthy woman, your lotus feet stay not at one place. Oppressed by the weight of your full breast, your waist gets fatigued and your clear vision grows dull, as it were. Pray, braid your comely hair. Thus the asuras of clouded understanding took the evening twilight that showed itself in the form of a young woman for an alluring damsel and seized her. कासिकस्यासिरम्भोरु को वार्थस्तेऽत्र भामिनी रूपद्रविणपण्येन दुर्भगान्नो विबाधसे या वा काचित्त्वमबले दिष्ट्या सन्दर्शनं तव उत्सुनोषि क्षमाणानां कन्दुकक्रीडया मनः नैकत्र ते जयति शालिनि पादपद्मम् घ्नन्त्या मुहुः करतलेन पतत्पतङ्गम् मध्यं विषीदति बृहत्स्तनभारभीतम् शान्तेव दृष्टिरमलासु शिखासमूहः इति सायन्तनीं सन्ध्याम् असुराः प्रमदायतीं प्रलोभयन्तीं जगृहुः मत्वा मूढधियः स्त्रियम् प्रहस्य भावगम्भीरम् जिघ्रन्त्यात्मानमात्मना जिघ्नन्त्यात्मानमात्मना जिघ्र जिघ्र जिघ्रन्त्यात्मानमात्मना कान्त्या ससर्ज भगवान् गन्धर्वाप्सरसाङ्गणान् विससर्ज तनुन्तां वै ज्योत्स्नां कान्तिमतीं प्रियाम् एव चाददुः प्रीत्या
तयेव चाददुः प्रीत्या विश्वावसु पुरोगमाः विश्वावसुपुरोगमाः दृष्ट्वा भूतपिशाचांश्च सृष्ट्वा भूतपिशाचांश्च भगवानात्मतन्द्रिणा भगवानात्मतन्त्रिणा दिग्वाससो मुक्तकेशान् दिग्वाससो मुक्तकेशान् ईक्ष्य चामीलयदृशौ वीक्ष्य चामीलयदृशौ जगृहुस्तद्विसृष्टान्ताम् जगृहुस्तद्विसृष्टान्ताम् जृम्भणाख्यान्तनुम् प्रभोः जृम्भणाख्यान्तनुम् प्रभोः निद्रामिन्द्रियविक्लेदः निद्रामिन्द्रियविक्लेदः यया भूतेषु दृश्यते यया भूतेषु दृश्यते येनोच्छिष्टान् दर्शयन्ति येनोच्छिष्टान् दर्शयन्ति तमुन्मादं प्रचक्षते तमुन्मादं प्रचक्षते रहस्य भावगम्भीरं जिघ्रन्त्यात्मानमात्मना कान्त्या ससर्ज भगवान् गन्धर्वाप्सरसाङ्गणान् विससर्ज तनुन्तां वै ज्योत्स्नां कान्तिमतीं प्रियां तयेव चाददुः प्रीत्या विश्वावसुपुरोगमाः सृष्ट्वा भूतपिशाचांश्च भगवानात्मतन्त्रिणा दिग्वाससो मुक्तकेशान् वीक्ष्य चामीलयदृशौ जगृहुस्तद्विसृष्टान्तां जृम्भणाख्यान्तनुं प्रभोः निद्रामिन्द्रियविक्लेदः यया भूतेषु दृश्यते येनोचिष्टा दर्शयन्ति तमुन्मातं प्रचक्षते. Thank you, Lalitama. With a laugh full of deep significance, the worshipful Brahma, evolved by his own loveliness, which seemed to enjoy itself by itself, hosts of Gandharvas and Apsaras. He gave up that shining and beloved form, made of moonlight, Vishvasu, and other Gandharvas themselves gladly took possession of it. The glorious Brahma next evolved out of his sloth the Bhutas and Pishachas, but he closed his eyes when he saw them stand naked with their hair disheveled. The Bhutas and Pishachas themselves took possession of the body in the form of Vyon, thrown off by Brahma, the Lord of Peace. It is also known as sleep, which causes the mouth, etc., of living beings to eject running saliva. And these very Bhutas and Pishachas attack men who are rendered impure in this way, and such attack of theirs is spoken of as insanity. रहस्य भावगम्भीरं जिघ्रन्त्यात्मानमात्मना कान्त्या ससर्ज भगवान् गन्धर्वाप्सरसाङ्गणान् विससर्ज तनुन्तां वै ज्योत्स्नां कान्तिमतीं प्रियां तयेव चाददुः प्रीत्या विश्वावसुपुरोगमाः सृष्ट्वा भूतपिशाचांश्च भगवानात्मतन्द्रिणा दिग्वाससो मुक्तकेशान् वीक्ष्य चामीलयदृशौ जगृहुस्तद्विसृष्टान्तां जृम्भणाख्यान्तनुं प्रभोः निद्रामिन्द्रियविक्लेदः यया भूतेषु दृश्यते येनोच्छिष्टां दर्शयन्ति तमुन्मादं प्रचक्षते. Radha Krishnan ji, next 6 verses. ऊर्जस्वन्तं मन्यमानः ऊर्जस्वन्दं मन्यमानः आत्मानं भगवानजः आत्मानं भगवानजः साध्यान् गणान् पितृगणान् साध्यान् गणान् पितृगणान्
परोक्षेणासृजत् प्रभुः परोक्षेणासृजत् प्रभुः त आत्मसर्गं तङ्कायम् न आत्मसर्गन्तं कायं त आत्मसर्ग त आत्मसर्गन्तं कायं पितरः प्रतिपेदिरे पितरः प्रतिपेदिरे साध्येभ्यश्च पितृभ्यश्च साध्येभ्यश्च पितृभ्यश्च कवयो यद्वितन्वते कवयो यद्वितन्वते Do these two first. ऊर्जस्वन्दं मन्यमानः आत्मानं भगवानजः साध्यान् गणान् पितृगणान् परोक्षेणामृसृजत् प्रभुः त आत्मसर्गन्तं कायं पितरः प्रतिपेदिरे साध्येभ्यश्च पितृभ्यश्च कवयो यद्वितन्वते Recognize himself as full of vigor and energy. The worshipful Brahma, the Lord of beings, evolved out of his invisible form the hosts of sadhyas and pitris. The pitris themselves took possession of that invisible body, the source of their existence. It is through the medium of this invisible body that those well versed in the ritual offer oblations to the sadhyas and the pitris in the form of their departed ancestors on the occasion of Shraddha, etc. ऊर्जस्वन्तं मन्यमानः आत्मानं भगवानजः साध्यान् गणान् पितृगणान् परोक्षेणासृजत् प्रभुः त आत्मसर्गन्तं कायम् इतरः प्रतिपेदिरे साध्येभ्यश्च पितृभ्यश्च कवयो यद्वितन्वते सिद्धान् विद्याधरांश्चैव सिद्धान् विद्याधरांश्चैव तिरोधानेन सोऽसृजत् तिरोधानेन सोऽसृजत् तेभ्यो ददात्तमात्मानम् तेभ्यो ददात्तमात्मानम् अन्तर्धानाख्यमद्भुतम् अन्तर्धानाख्यमद्भुतम् स किन्नरान् किं पुरुषान् स किन्नरान् किं पुरुषान् प्रत्यात्मेनासृजत् प्रभुः प्रत्यात्मेनासृजत् प्रभुः मानयन्नात्मनात्मानम् मानयन्नात्मनात्मानम् आत्माभासं विलोकयन् आत्माभासं विलोकयन् ते तु तज्जगृहूरूपम् ते तु तज्जगृहूरूपम् त्यक्तं यत्परमेष्ठिना त्यक्तै यत्परमेष्ठिना मिथुनीभूय गायन्तः मिथुनीभूय गायन्तः तमेवोषसि कर्मभिः तमेवोषसि कर्मभिः देहेन वै भोगवता देहेन वै भोगवता शयानो बहुचिन्तया शयानो बहुचिन्तया सर्गेऽनुपचिते क्रोधात् So ending. सर्गेऽनुपचिते क्रोधात् उत्ससर्जः तद्वपुः उत्ससर्जः तद्वपुः Yes. सिद्धान् विद्याधरांश्चैव तिरोधानेन सोऽसृजत् तेभ्यो ददात्तमात्मानम् अन्तर्धानाख्यमद्भुतम् स किन्नरान् किं पुरुषान् प्रत्यात्मेनासृजत् प्रभुः मानयन्नात्मनात्मानम् आभासं
आत्माभासं विलोकयन् तेदु तद् तेदु तद्गृहुरूपम् Jagruhu. Jagruhu. तेजु तज्जग् तेदु तज्जगृहुरूपं त्यक्तय्यत् परमेष्ठिनां मिथुनीभूय गायन्तः तमेवोषसि कर्मभिः देहेन वै भोगवता शयनो बहुचिन्तया सर्गेऽनुपचिते क्रोधात् उत्ससर्जः तद्वपुः. Thank you, Radhakrishnan Singh. By his faculty of remaining hidden from view, Brahma evolved a species of living beings called the Siddhas and the Vidyadharas and gave them that marvelous form of his known by the name of Antardhana, the faculty of remaining hidden from view. One day, Brahma, the Lord of beings, beheld his own reflection in water and admiring himself through that, evolved the Kim Purushas as well as Kinnaras out of that very reflection. They took possession of that shadow form which was left by Brahma. That is why they sing his praises by recounting his exploits at daybreak every morning with their spouses. Siddhan Vidyadharam Shaiva Tirodhanena Sosrujat Tebhyo Dadattamatmanam Antardhanakhyam Adbhutam Sakinnaran Kim Purushan Pratyatmenna Srujat Prabhu मानयन्नात्मनात्मानम् आत्माभासं विलोकयन् ते तु तज्जगृहूरूपं त्यक्तं यत्परमेष्टिना मिथुनीभूय गायन्तः तमेवोषसि कर्मभिः. Sajivji, the last 6 verses. First we chant that one verse, then we do that remaining. ये हि यन्तामुतः केशाः ये हि यन्तामुतः केशाः अहयस्तेऽङ्गजद्मिरे अहयस्तेऽङ्गजज्ञिरे सर्पाः प्रसर्पतः क्रूराः सर्पाः प्रसर्पतः क्रूराः सर्पाः प्रसर्पतः क्रूराः प्रसर्पतः you are saying प्रसर्पतः Oh yeah. सर्पाः प्रसर्पतः क्रूराः नागाभोगोरुकन्धराः नागाभोगोरुकन्धराः This one verse first. ये हि यन्तात्मुतः केशाः अहयस्तेऽङ्गजज्ञिरे सर्पाः प्रसर्पतः क्रूराः नागाभोगोरुकन्धराः. Once Brahma lay with his body stretched at full length, much concerned over the fact that the work of creation had not proceeded apace, and in a sullen mood shed the body too. The hair that dropped from that body, as he apparently pulled them in a fit of excitement, were transformed into snakes, dear Vidura, while even as the body crawled along with its hands and feet contracted, there sprang from it ferocious serpents and nagas with their necks dilated in the form of food. देहेन वै भोगवता शयानो बहुचिन्तया सर्गेऽनुपचिते क्रोधात् उत्ससर्जः तद्वपुः ये हीयन्तामुतः केशाः अहयस्तेऽङ्गजद्निरे सर्पाः प्रसर्पतः क्रूराः नागा भोगोरुकन्धराः सात्मानं मन्यमानः स आत्मानं मन्यमानः कृतकृत्यमिवात्मभूः तदा मनून् ससर्जान्ते ससर्जान्ते मनसा लोकभावनान् तेभ्यः सोऽत्यसृजत् स्वीयम् पुरं पुरुषमात्मवान् तान् दृष्ट्वा ये पुरा सृष्टाः प्रशशंसुः प्रजापतिम्
अहो एतज्जगत्स्रष्टः अहो एतज्जगत्सृष्टः सुकृतं बत ते कृतं सुकृतं बत ते कृतं प्रतिष्ठितः क्रिया यस्मिन् प्रतिष्ठिता क्रिया यस्मिन् प्रतिष्ठितः क्रिया प्रतिष्ठितः क्रिया यस्मिन् साकमन्नमदावहे साकमन्नमदामहे तपसा विद्यया युक्तः तपसा विद्यया युक्तः योगेन सुसमाधिना योगेन सुसमाधिना ऋषीन् ऋषिर्हृषीकेशः ऋषीकेशः ससर्जाभिमताः प्रजाः ससर्जाभिमताः प्रजाः तेभ्यश्चैकैकशस्वस्य तेभ्यश्चैकैकशस्य देहस्यांशमदादजः देहस्यांशमदादजः यत्तत्समाधियोगर्धि योगर्ध यत्तत्समाधियोगर्धि तपो विद्याविरक्तिमत् sorry यत्तत्समाधि sorry I Last lost the line? track. last line Oh, यत्तत् समाधियोगधिर् योगर्धि तपो विद्याविरक्तिमत् यत्तत् समाधियोगधिर् तपो धीर विद्याविरक्तिमत् no Sorry. r is after gardhi गर्दि not Oh. dhir gardhi यतत् r is before समाधि dhi Okay. यतत् समाधियोगर्धिर् dhir is not there yogardi rekha Yogardi. is after that ga not after dhi Okay. योगर्धि यतत् समाधियोगर्धि तपो विरक्तिमत् ॐ तत्सत् इति श्रीमद्भागवते महापुराणे ॐ तत्सत् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे 20ोऽध्यायः हरि ओम् तत्सत् तृतीयस्कन्धे 20ोऽध्यायः हरि ओम् तत्सत् स आत्मानं मन्यमानः कृतकृत्यमिवात्मभूः तदा मनून् ससर्जान्ते मनसा लोकभावनान् तेभ्यः सोऽत्यसृजत्स्वीयं पुरं पुरुषमात्मवान् तान् दृष्ट्वा ये पुरा सृष्टाः प्रशशंसु प्रजापतिम् अहो एतज्जगत्सृष्टः सुकृतं बत ते कृतं प्रतिष्ठिता क्रिया यस्मिन् साकमन्नमदामहे तपसा विद्यया युक्तः योगेन सुसमाधिना ऋषिर्निर्षिर्ऋषिकेशः ससर्जाभिमताः प्रजाः त्रेभ्यश्चैकैकशस्वस्य देहस्यांशमदादजः यतत्समाधियोगर्धि तपो विद्याविरक्तिमत् ॐ तत्सत् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे 20ोऽध्यायः हरि ओम् तत्सत् One day, Brahma, the self-born creator, felt as if the object of his life had been accomplished. At that time, he evolved out of his mind, last of all,
the Manus who promote the welfare of the world. To them, the self-possessed creator gave his own human form. On seeing them, the Manus, those who had been created earlier, that is the gods, the Gandharvas, and so on, applauded Brahma, the lord of created beings. O creator of the universe, we are glad what you have produced is well done. Since all rituals acts such as pouring oblations into the sacred fire have been placed on a sound footing in this human form, we shall all share the sacrificial oblations with it. Having equipped himself with austere penance, adoration, yoga, concentration of mind, and samadhi, deep meditation, accompanied by dispassion, etc., and having controlled his senses, Brahma, the first seer, evolved the rishis, his beloved sons. To each one of these, the unborn creator gave a part of his own body, which was characterized by deep meditation, concentration of mind, supernatural power, austerity, adoration, and dispassion. Thus ends the 20th discourse in the book 3 of the great and glorious Bhagavata Purana, otherwise known as the Paramahamsa Samhita. Satmanam manyamanaha kritakrityamivatmabhuः तदा मनून् ससर्जान्ते मनसालोकभावनान् तेभ्यः सोऽत्यसृजत् स्वीयं पुरं पुरुषमात्मवान् तान् दृष्ट्वा ये पुरा सृष्टाः प्रशंसुः प्रजापतिः अहो एतज्जगत्स्रष्टः. Give me a minute, please. Sorry for this interruption. स आत्मानं मन्यमानः कृतकृत्यमिवात्मभूः तदा मनून् ससर्जान्ते मनसा लोकभावनान् तेभ्यः सोऽत्यसृजत् स्वीयं पुरं पुरुषमात्मवान् तान् दृष्ट्वा ये पुरा सृष्टाः प्रशंसुः प्रजापतिम् अहो एतज्जगत्स्रष्टः सुकृतं बत ते कृतं प्रतिष्ठितः क्रिया यस्मिन् साकमन्नमदामहे तपसा विद्यया युक्तः योगेन सुसमाधिना ऋषीन् ऋषिर्षिकेशः
ससर्जाभिमताः प्रजाः तेभ्यश्चैकैकशः स्वस्य देहस्यांशमदादजः यत्तत्समाधियोगर्धितपो विद्याविरक्तिमत् ॐ तत्सत् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे विंशोऽध्यायः। सदा सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। With his immense kripa, we completed this chapter. Let's get into the next chapter. Nikhilaji. Athaika Vimshodhyayah. In this, the sage Kardama practices austere penance and the Lord confers boon on him. Vidura uvacha विदुर उवाच Svayambhuvasya cha manoho स्वायम्भुवस्य च मनोः Vamshah paramasammatah वंशः परमसम्मतः Kathyatam bhagavan yatra कथ्यतां भगवन् यत्र मैथुनेर्नैधिरे प्रजाः मैथुनेनैर्धिरे प्रजाः प्रियव्रतोत्तानपादौ प्रियव्रतोत्तानपादौ सुतौ स्वायम्भुवस्य वै स्तुतौ स्वायम्भुवस्य वै यथा धर्मं जुगुपतुः यथा धर्मं जुगुपतुः सप्तद्वीपवतीं महीम् सप्तद्वीपवतीं महीम् तस्य वै दुहिता ब्रह्मन् तस्य वै दुहिता ब्रह्मन् देवहूतीति विश्रुता देवहूतीति विश्रुता पत्नी प्रजापतेरुक्ता पत्नी प्रजापतेरुक्ता कर्दमस्य त्वया नघ कर्दमस्य त्वया नघ तस्यां स वै महायोगी तस्यां स वै महायोगी युक्तायां योगलक्षणैः युक्तायां योगलक्षणैः ससर्जकतिधा वीर्यम् ससर्जकतिधा वीर्यम् तन्मे शुश्रूषवे वद तन्मे शुश्रूषवे वद रुचिर्यो भगवान् ब्रह्मन् रुचिर्यो भगवान् ब्रह्मन् दक्षो वा ब्रह्मणः सुतः दक्षो वा ब्रह्मणः सुतः यथा ससर्ज भूतानि यथा ससर्ज भूतानि लब्ध्वा भार्यां च मानवीम् लब्ध्वा भार्यां च मानवीम् Do this much first. विदुर उवाच स्वायम्भुवस्य च मनोः वंशः परमसम्मतः कथ्यतां भगवन् यत्र मैथुनेनैर्धिरे प्रजाः प्रियव्रतोत्तानपादौ सुतौ स्वायम्भुवस्य वै यथा धर्मं जुगुपतुः सप्तद्वीपवतीं महीम् तस्य वै दुहिता ब्रह्मन् देवहूतीति विश्रुता पत्नी प्रजापतेरुक्ता कर्दमस्य त्वया नघ तस्यां स वै महायोगी युक्तायां योगलक्षणैः ससर्जकतिधा वीर्यम् तन्मे शुश्रूषवे वद रुचिर्यो भगवान् ब्रह्मन् दक्षो वा ब्रह्मणः सुतः यथा ससर्ज भूतानि लब्ध्वा भार्यां च मानवीम् Vidura said, the line of Swayambhuva Manu was the one most esteemed by all. Pray give me, O worshipful sage, an account of that race, the progeny of which multiplied through sexual union. You have already told us that the two sons of Swayambhuva, Priyavrata and Uttanapada, piously ruled over the entire globe with its 7 divisions, Dvipas as they are called. His daughter,
known by the name of Devahuti, O holy Brahmana, has been spoken of by you as the spouse of sage Kardama, a lord of created beings. O sinless one, how many issues did that great yogi beget through that princess who was endowed with 8 limbs of yoga, such as 5 yamas and so on? Pray, tell me all this, keen as I am to hear. Similarly, O holy sage, tell me how the worshipful Ruchi, another lord of created beings, and Daksha, a son of Brahma, and also a lord of created beings, procreated children after securing as their wife the other 2 daughters of Swayambhuva Manu, Akuti and Prasuti, respectively. विदुर उवाच स्वायम्भुवस्य च मनोः वंशः परमसम्मतः कथ्यतां भगवन् यत्र मैथुनेनैधिरे प्रजाः प्रियव्रतोत्तानपादौ सुतौ स्वायम्भुवस्य वै यथा धर्मं जुगुपतुः सप्तद्वीपवती महीं तस्य वै दुहिता ब्रह्मन् देवहूतीति विश्रुता पत्नी प्रजापतेरुक्ता कर्दमस्य त्वया नघ तस्यां स वै महायोगी युक्तायां योगलक्षणैः सससर्ज कथिधा वीर्यं तन्मे शुश्रूषवे वद रुचिर्यो भगवान् ब्रह्मन् दक्षो वा ब्रह्मणः सुतः यथा ससर्ज भूतानि लब्ध्वा भार्यां च मानवीन् मैत्रेय उवाच मैत्रेय उवाच प्रजासृजेति भगवान् प्रजासृजेति भगवान् कर्दमो ब्रह्मणोदितः कर्दमो ब्रह्मणोदितः सरस्वत्यां तपस्तेपे सरस्वत्यां तपस्तेपे सहस्राणां समादश सहस्राणां समादश ततः समाधियुक्तेन ततः समाधियुक्तेन क्रियायोगेन कर्दमः क्रियायोगेन कर्दमः सम्प्रपेदे हरिं भक्त्या सम्प्रपेदे हरिं भक्त्या प्रपन्नवरदाशुषम् प्रपन्नवरदाशुषम् तावत् प्रसन्नो भगवान् तावत् प्रसन्नो भगवान् पुष्कराक्षः कृते युगे पुष्कराक्षः कृते युगे दर्शयामास तं क्षत्रः दर्शयामास तं क्षत्तः शाब्दं ब्रह्म ददद्वपुः शाब्दं ब्रह्म दधद्वपुः मैत्रेय उवाच प्रजासृजेति भगवान् कर्दमो ब्रह्मणोदितः सरस्वत्यां तपस्तेपे सहस्राणां समादश ततः समाधियुक्तेन क्रियायोगेन कर्दमः सम्प्रपेदे हरिं भक्त्या प्रपन्नवरदाशुषम् तावत् प्रसन्नो भगवान् पुष्कराक्षः कृते युगे दर्शयामास तं क्षत्तं शब्दं ब्रह्म दधद्वपुः दर्शयामास तं क्षत्तः and शाब्दम् दर्शयामास तं क्षत्तः तं क्षत्तः. You said kshattam, for that I said kshattah, and you said shabdam, for that I said shabdam. Shall I? दर्शयामास तं क्षत्तः शाब्दं ब्रह्म दधद्वपुः. Yes, correct. Maitreya replied, commanded by Brahma in the words, beget children, the worshipful Kardama practiced penance on the bank of the river Saraswati for a period of 10,000 years. During that penance, the sage Kardama devoutly waited upon Sri Hari, the bestower of blessings on those who flee to him for protection through various modes of worship, accompanied by deep meditation. Pleased with his austerities, O Vidura, the lotus-eyed Lord showed himself to him at the beginning of Satyuga in the form consisting of his own divine essence, which is ordinarily known only through the divine word, the Vedas.
मैत्रेय उवाच प्रजासृजेति भगवान् कर्दमो ब्रह्मणोदितः सरस्वत्यां तपस्तेपे सहस्राणां समादश गतः समाधियुक्तेन क्रियायोगेन कर्दमः सम्प्रपेदे हरिं भक्त्या प्रपन्नवरदाशुषं तावत् प्रसन्नो भगवान् पुष्कराक्षः कृते युगे दर्शयामास तं क्षत्तः शाब्दं ब्रह्म दधद्वपुः सतं विरजमर्काभम् ततं विरजमर्काभम् सितपद्मोत्पलस्रजम् स्थितपद्मोत्पलस्रजम् स्निग्धनीलालकव्रात वक्त्राब्जं विरजोऽम्बरम् स्निग्धलीलाकव्रातवक्त्राब्जम् स्निग्धनीलालकव्रात स्निग्धलीलाकव्रत लक लक स्निग्धलीलाकव्रात no स्निग्धनीलालकव्रात वक्त्राब्जम् स्निग्धलीलालवक्व्रात लक लक Sir, where am I making mistake? स्निग्ध नीला लक स्निग्धलीला okay. लक लक स्निग्धलीला लकव्रात वक्त्र विरजोम्बरम् सतं विरजमर्काभं सितपद्मोत्पलस्रजं स्निग्धलीलालकव्रात वक्त्राब्जं विरजोम्बरम् स्निग्ध नीला not लीला नीला sorry स्निग्धलीला not लीला नीला नीला स्निग्धनीला लकव्रात वक्त्राब्जं विरजोम्बरम् किरीटिनं कुण्डलिनं किरीटिनं कुण्डलिनं शङ्खचक्रगदाधरम् शङ्खचक्रगदाधरम् श्वेतोत्पलक्रीडनकम् मनस्पर्शस्मिते क्षणम् विन्यस्तचरणाम्भोजम् अंसदेशे गरुत्मतः दृष्ट्वा खेव स्थितं वक्षः प्रियङ्कौस्तुभकन्धरम् जातहर्षोपतन्मूर्ध्ना चितौ लब्धमनोरथः गीर्भिस्त्वभ्यगृणात् प्रीतिः स्वभावात्मा कृताञ्जलिः गीर्भिस्त्वाभ्यगृणात् प्रीतिः स्वभावात्मा कृताञ्जलिः किरीटिनं कुण्डलिनं शङ्खचक्रगदाधरं श्वेतोत्पलक्रीडनकं मनस्पर्शस्मिते क्षणं विन्यस्तचरणाम्भोजम् अंसदेशे गरुत्मतः दृष्ट्वा खेव स्थितं वक्षः श्रियङ्कौस्तुभकन्धरम् जातहर्षोपतन्मूर्ध्ना क्षितौ लब्धमनोरथः गीर्भिस्त्वभ्यगृणात् प्रीतिः स्वभावात्मा कृताञ्जलिः. Thank you, Nikhilaji. Kardama beheld the Lord in his purely divine form, effulgent like the sun, wearing a garland of white lotuses and water lilies, and clad in spotless yellow silk. His lotus face fringed with sleek dark locks of curly hair. Adorned with a crown and earrings, he held his characteristic conch, discus, and mace in three of his hands, and a white lily to play with in his fourth hand. While his smiling look captivated the heart, having set his lotus feet on the shoulders of Garuda,
he stood in the air with a golden streak, symbol of goddess Lakshmi, on his breast and famous Kaustuba gem suspended from his neck. Having realized the ambition of his life and full of joy, the sage fell prostrate, with his head touching the ground, and rising, began to extol the Lord in the following words, with a mind naturally full of love and his palms joined in prayer. Satam virajamarkabham sita padmotpalasrajam snigdha neelalakrata vaktrabjam virajombaram किरीटिनं कुण्डलिनं शङ्खचक्रगदाधरं श्वेतोत्पलक्रीडनकं मनस्पर्शस्मितेक्षणं विन्यस्तचरणां भोजम् अंसदेशे गरुत्मतः दृष्ट्वा थेव स्थितं वक्षः श्रियं कौस्तुभकन्धरं जातहर्षोपतन्मूर्धा क्षितौ लब्धमनोरथः गीर्भिस्त्वभ्यगृणात् प्रीतिस्वभावात्मा कृताञ्जलिः. राजम्मा ऋषिरुवाच ऋषिरुवाच जुष्टं बताद्याखिलसत्त्वराशेः जुष्टं बताद्याखिलसत्त्वराशेः सांसिध्यमक्ष्णोस्तव दर्शनान्नः सांसिध्यमक्ष्णोस्तव दर्शनान्नः यद्दर्शनं जन्मभिरीड्य सद्भिः यद्दर्शनं जन्मभिरीड्य सद्भिः आशासते योगिनो रूढयोगाः आशासते योगिनो रूढयोगाः ये मायया ते हतमेधसस्त्वत् ये मायया ते हतमेधसस् ये मायया ते हतमेधसत्स्त्वत् सस्त्वत् सत्स्त्वत्. Yeah. Hmm. But there is a hyphen over there. Maybe continuation is there. No, मेधसस्त्वत् त्वत् पादारविन्दम्. पादारविन्दं भव सिन्धुपोतम् पादारविन्दं भव सिन्धुपोतम् उपासते कामलवाय तेषाम् उपासते कामलवाय तेषाम् राशीष कामान् निरयेऽपि ये स्युः राशीष कामान् निरयेऽपि ये स्युः तथा स चाहं परिवोढुकामः तथा स चाहं परिवोढुकामः समानशीलां गृहमेधधेनुम् समानशीलां गृहमेधधेनुम् उपेयिवान्मूलमशेषमूलम् उपेयिवान्मूलमशेषमूलम् दुराशयः कामदुघाङ्घ्रिपस्य दुराशयः कामदुःखाङ्घ्रिपस्य प्रजापतेस्तेव च साधीशतन्त्या प्रजापतेस्तेव च साधीशतन्त्या लोकः किलायं कामहतोऽनुबद्धः लोकः किलायं कामहतोऽनुबद्धः अहं च लोकानुगतो वहामि अहं च लोकानुगतो वहामि बलिं च शुक्लानिमिषाय तुभ्यम् बलिं च शुक्लानिमिषाय तुभ्यम्. These Shall I four repeat? verses. Yes. Okay. ऋषिरुवाच जुष्टं बताद्याखिलसत्त्वराशेः सांसिध्यमक्ष्णोस्तव दर्शनान्नः यद्दर्शनं जन्मभिरीड्य सद्भिः आशासते योगिनो रूढयोगाः ये मायया ते हतमेधसस्त्वत् पादारविन्दं भव सिन्धुपोतम् उपासते कामलवाय तेषाम् राशीष कामान् निरयेऽपि ये स्युः तथा स चाहं परिवोढुकामः
समानशीलां गृहमेधधेनुम् उपेयिवान्मूलमशेषमूलम् दुराशयः कामदुःखाङ्घ्रिपस्य प्रजापतेस्ते वचसाधीशतन्त्या लोकः किलायः कामहतोऽनुबद्धः अहं च लोकानुगतो वहामि बलिं च शुक्लानिमिषाय तुभ्यम्. Thank you, ma. Lalita ma, next 4 verses. Lokansh lokānugatan paṣūṣca लोकांश्च लोकानुगतान् पशूंश्च हित्वा श्रितास्ते चरणातपत्रम् हित्वा श्रितास्ते च चरणातपत्रम् परस्परं त्वद्गुणवादसीधु पीयूषनिर्यापितदेहधर्माः परस्परं तद्गुणवादसीधो पीयूषनिर्यापितदेहधर्माः न ते जराक्षभ्रमिरायुरेषाम् न ते जराक्षभ्रमिरायुरेषाम् त्रयोदशारन्त्रिशतं षष्टिपर्व त्रयोदशारन्त्रिशतं षष्टिपर्व षण्येम्यनन्तच्छदि यत्रिणाभिः षण्येम्यनन्तच्छदि यत्रिणाभिः करालस्रोतो जगदाच्छिद्य धावत् करालस्रोतो जगदाच्छिद्य धावत् एकस्वयं सञ्जगतस्य सृक्षया द्वितीययात्मन्नधियोगमायया एकस्वयं सञ्जगतस्य सृक्षया धियोगमायया सृजस्य दः पासि पुनर्ग्रसिष्यसे सृजस्य दः पासि पुनर्ग्रसिष्यसे यथोर्णनाभेर्भगवन् स्वशक्तिभिः यथोर्णनाभिर्भगवन् स्वशक्तिभिः नैतद्बताधीशपदं तवेप्सितम् नैतद्बताधीशपदं तद्वेप्सितम् यन्मायया नस्तनुषे भूतसूक्ष्मम् यन्मायया नस्तनुषे भूतसूक्ष्मम् अनुग्रहायास्त्वय्यर्हि मायया अनुग्रहायास्त्वपि यर्हि मायया लसत्तुलस्यातनुवा विलक्षितः लसत्तुलस्यातनुवा विलक्षितः लोकांश्च लोकानुगतान् पशूंश्च हित्वा श्रितास्ते चरणातपत्रम् परस्परं त्वद्गुणवादसीधो पीयूषनिर्यापितदेह धर्माः न ते जराक्षभ्रमिरायुरेषाम् त्रयोदशारन्त्रिशतं षष्टिपर्व षण्येऽप्यनन्तच्छदि यत्रिणाभिः करालस्रोतो जगदाच्छिद्य धावत् एकस्वयं सञ्जगतस्य सृक्षया द्वितीययात्मन्निधियोगमायया सृजस्य दः पासि पुनर्ग्रसिष्यसे यथोर्णनाभिर्भगवन् स्वशक्तिभिः नैतद्वदाधीशपदं तवेप्सितम् यन्मायया नस्तनुषे भूतसूक्ष्मम् अनुग्रहायास्त्वपि यर्हि मायया लसत्तुलस्यातनुवा विलक्षितः. Yes, thank you, Lalita ma. The sage said, the fruit of our eyes has been fully attained today by beholding you, the repository of all goodness, whose sight, O praiseworthy Lord, is coveted even by yogis established in yoga after going through higher and still higher births. Your lotus feet are a veritable vessel to take one across the ocean of mundane existence.
Only they who have been deprived of their senses by your Maya worship those feet with a view of attaining the trivial and momentary pleasures of sense that can be had even in hell. You, however, O Lord, bestow on them such pleasures of sense too. You are a wish-yielding tree, while my heart is impure, therefore desirous of marrying a girl of like disposition that may prove a veritable cow of plenty in my married life. I too have likewise sought the shelter of your feet, which are the source of all blessings. Constantly smitten by desire, this world, O Lord of the universe, is bound like a beast by the cord of the word uttered by you, the Lord of created beings. Following the ways of the word, I too, O embodiment of unalloyed virtue, bear offerings in the shape of beautiful obedience to you, who appear as time. Turning their back on worldly minded men as well as on the human beasts like me who follow them, your devotees seek the protection of your feet that afford shelter like an umbrella against the sun of metempsychosis and meet the requirements of the body in the shape of hunger, thirst, and so on by drinking the inebriating nectar of your praises uttered before one another. Your wheel in the shape of time, which has three navels in the shape of three divisions of the year, consisting of 4 months each, rotates through the axle of imperishable Brahma. It has 13 spokes representing 13 months, including the additional month intercalated every third year. 360 joints corresponding to the same number of days comprised in a year, 6 rims in the shape of 6 seasons, and numberless leaves in the shape of moments carved on it. Though cutting short the span of life of the entire creation by its revolution, this wheel of tremendous velocity cannot touch the lifespan of these, your devotees. O Lord, though one without a second, you assume in a form of you assume in yourself the Yoga Maya, your wonderful creative energy, which is no other than you, with a view to creating the universe and with the help of potencies like sattva emanating from the said Yoga Maya, bring forth and preserve and will then reabsorb the universe into yourself. Even as the spider spins a cobweb, maintains it, and then swallows it up. Although we know it is not liked by you, O Supreme Lord, that you should provide us, your devotees, by dint of your Maya, deluding potency, with the pleasures of sense, let them come to us for our ultimate good. When you have appeared before us in a form of adorned with splendid breath of tulasi leaves, a form which looks finite through Maya. ऋषिरुवाच जुष्टं बताद्याखिल सत्त्वराशेः सांसिध्यमक्ष्णोस्तव दर्शनान्नः यद्दर्शनं जन्मभिरीड्य सद्भिः आशासते योगिनो रूढयोगाः ये मायया ते हतमेधसस्त्वत्पादारविन्दं भव सिन्धुपोतम् उपासते कामलवाय तेषां रासीश कामान् निरयेऽपि ये स्युः तथा स चाहं परिवोढुकामः समानशीलां गृहमेधधेनुम् उपेयित्वान्मूलमशेषमूलम् दुराशयः कामतुभाङ्घ्रिपस्य प्रजापतेस्तेव च साधीशतन्त्या लोकः किलायं कामहतोऽनुबद्धः अहं च लोकान् गतो वहामि बलिं च शुक्लानिमिषाय तुभ्यम् लोकांश लोकानुगतान् पशूंश्च हित्वा श्रितास्ते चरणातपत्रम् परस्परं त्वद्गुणवादसीद् पीयूष निर्यापितदेहधर्माः न ते जराक्षभ्रमिरायुरेषां त्रयोदशारं षष्टिपर्व षण्णेम्यनन्तच्छति यत्प्रिणाभिः करालस्रोतो जगदाच्छिद्य धावत् एकस्वयं सञ्जगतस्य सुक्षया द्वितीययात्मन्नधियोगमायया सृजस्य दः पासि पुनर्ग्रसिष्यसे यथोर्णनाभिर्भगवन् स्वशक्तिभिः
नैतद्बताधीशपदर्थवेप्सितम् यन्मायया नस्तनुषे भूतसूक्ष्मम् अनुग्रहाया स्वपि यर्हि मायया लसत्तुलस्या तनुवादिलक्षितः। राधाकृष्णन् जी। तन्त्वानुभूत्योपरतक्रियार्थम् तन्त्वानुभूत्योपरतक्रियार्थम् स्वमायया वर्तितलोकतन्त्रम् स्वमायया वर्तितलोकतन्त्रम् नमाम्यभीक्ष्णम् नमनीयपादसरोजमल्पीयसि कामवर्षा नमाम्यभीक्ष्णम् नमनीयपादः सरोजमल्पीयसि कामवर्षम्। ऋषिरुवाच ऋषिरुवाच इत्यव्यलीकम् प्रणुतोऽब्जनाभः इत्यव्यलीकम् प्रणुदोऽब्जनाभः तमाबभाषे वचसामृतेन तमाभभाषे वजसामृतेन सुपर्णपक्षोपरिरोचमानः सुपर्णपक्षोपरिरोचमानः प्रेमस्मितोद्वीक्षणविभ्रमद्भ्रूः प्रेमस्मिदोद्वीक्षणविभ्रमद्भ्रूः These two. तन्त्वानुभूत्योपरतक्रियार्थम् स्वमायया वर्तितलोकतन्त्रम् नमाम्यभीक्ष्णम् नमनीयपादः सरोजमल्पीयसि कामवर्षम्। ऋषिरुवाच इत्यव्यलीकम् प्रणुदोऽब्जनाभः तमाभभाषे वजसामृतेन सुवर्णपक्षोपरिरोचमानः प्रेमस्थितोद्वीक्षणविभ्रमद्भ्रूः। Although by virtue of your self-realization, you have ever ignored the consequences of your activity. You have conducted the affairs of the world by your own Maya and showered the desired blessings even on those who adore you with some interested motive. I repeatedly bow to you, whose lotus feet are worthy of reverence to all. Maitreya resumed, sincerely extolled in the aforesaid words, Lord Vishnu, whose navel is distinguished by lotus, and who shone on the shoulders of Garuda, replied in accents sweet as nectar, his eyebrows gracefully moving as he regarded the sage with a smile full of affection. तन्त्वानुभूत्योपरतक्रियार्थम् स्वमायया वर्तितलोकतन्त्रम् नमाम्यभीक्ष्णम् नमनीयपादसरोजमल्पीयसि कामवर्षम्। ऋषिरुवाच इत्यव्यलीकम् प्रणुतोऽब्जनाभः तमाबभाषे वचसामृतेन सुपर्णपक्षोपरिरोचमानः प्रेमस्मितोद्वीक्षणविभ्रमद्भ्रूः। Two more verses, Radhakrishnan-ji. Shri Bhagavanuvāca श्रीभगवानुवाच Viditva tava chaityam me विदित्वा तव चैत्यं मे Puraiva samayojitat पुरैव समयोजितत् Yadarthamatmaniyamaihi यदर्थमात्मनियमैः Tvayaivaaham samarchitaha त्वयैवाहं समर्चितः Navai jatu mrishaiva syat न वै जातुमृषैव स्यात् Prajadhyakshamadarhanam प्रजाध्यक्षमदर्हणम् Bhavatvidheshvatitaram भवद्विधेष्वतितराम् मयि सङ्गृभितात्मनाम्. मयि सङ्गृभीतात्मनाम्। These two verses. श्रीभगवानुवाच विदित्वा तव चैत्यं मे पुरैव समयोजितत्
यदत्तमात्मनियमैः त्वयैवाहं समर्चितः न वै जातुमृषैव स्यात् प्रजाध्यक्षमदर्हणं भवद्विदेष्वतितरं मयि संगृभीतात्मनाम्. Sajiv ji, next 4 verses. Thank you, Radhakrishnan ji. Prajapati Sutta Samran. Sorry. 1, 2, 3, 4, 5, 6. Ha. Prajapati Sutta Samran Manur Vikhyata Mangalaha. प्रजापतिः सुतः सम्रान्मनुर्विख्यातमङ्गलः ब्रह्मावर्तयोधिवसन् ब्रह्मावर्तयोधिवसन् शास्ति सप्तार्णवां महीम् शास्ति सप्तार्णवां महीम् सचेह विप्रराजर्षिः सचेह विप्रराजर्षिः महिष्या शतरूपया महिष्या शतरूपया आयास्यति दिदृक्षुस्त्वाम् आयास्यति दिदृक्षस्त्वाम् परश्वो धर्मकोविदः परश्वो धर्मकोविदः आत्मजामसितापाङ्गीम् आत्मजामसितापाङ्गीम् वयशीलगुणान्विताम् वयशीलगुणान्विताम् मृगयन्तीम् पतिम् दास्यति मृगयन्तीं पतिं दास्यति अनुरूपायते प्रभो अनुरूपायते प्रभो मृगयन्तीम् पतिम् दास्यत्यनुरूपाय. If you are able to say, you can keep it together. Dasyatyanurupaya, dasyati anurupaya. Because if we do dasyati, we are breaking the chandas. There will be 9 alphabets into it. Samahitan, one more, right? Yeah. Samahitante hridayam समाहितन्ते हृदयम् yatre man parivatsaran यत्रेमान् परिवत्सरान् Satvam brahmandrpavadhuho सा त्वां ब्रह्मन्नृपवधूः काममाशु भजिष्यति. काममाशु भजिष्यति प्रजापतिः सुतः सम्रान्मनुर्विख्यातमङ्गलः ब्रह्मावर्तयोधिवसन् शास्ति सप्तार्णवां महीम् सचेह विप्रराजर्षिः महिष्या शतरूपया आयास्यति दिदृक्षुस्त्वां परश्वो धर्मकोविदः आत्मजामसितापाङ्गीं वयशीलगुणान्वितां मृगयन्तीं पतिं मृगयन्तीं पतिं दास्यत्यनुरूपायते प्रभो समाहितन्ते हृदयं यत्रेमान् परिवत्सरान् सा त्वां ब्रह्मनृपवधूः काममाशु भजिष्यति. Sajidji, Padmaji, the last 4. Mithulaji, your second round I had done with your first itself, the 12 verses. Last 4 verses, Padmaji. Yata atma bhritam viryam. वर्षा जी यात आत्मभृतं वीर्यं नवधा प्रसविष्यति. नवधा प्रसविष्यति वीर्ये त्वदीये ऋषयः. वीर्ये त्वदीये ऋषयः आधास्यन्त्यञ्जसात्मनः. आधास्यन्त्यञ्जसात्मनः त्वञ्च सम्यगनुष्ठाय. त्वञ्च सम्यगनुष्ठाय निदेशं उषत्तमः. निदेश Is there a refa? No, right? Not nirdeshan.
No? Okay. Nidesham. Ha. निदेशं निदेशम् उषत्तमः मयि तीर्थीकृता शेषक्रियार्थो मां प्रपत्स्यसे मयि तीर्थीकृता शेषक्रियार्थो मां प्रपश्यसे ट्यून् कृत्वा मयि दयां च जीवेषु कृत्वा दयां च जीवेषु दत्त्वा चाभयमात्मवान् दत्त्वा दत्त्वा चाभयमात्मवान् मय्यात्मानं सह जगत् मय्यात्मानौ सह जगद् द्रक्ष्यस्यात्मनि चापि माम् द्रक्ष्यस्यात्मनि चापि माम् सहाहं स्वांशकलया सहाहं स्वांशकलया त्वद्वीर्येण महामुने त्वद्वीर्येण महामुने तव क्षेत्रे देवहूत्याम् तव क्षेत्रे देवहूत्याम् प्रणेष्ये तत्त्वसंहिताम् प्रणेशे तत्त्वसंहिताम् यात आत्मभृतौ वीर्यं नवधा प्रसविष्यति वीर्ये त्वदीये ऋषयः आधास्यन्त्यञ्जसात्मनः त्वञ्च सम्यगनुष्ठाय निदेशम् उषत्तमः मयि तीर्थकृताशेषक्रियार्थो मा प्रपश्येसे कृत्वा दयां च जीवेषु दत्त्वा चाभयमात्मवान् मय्यात्मानौ सह जगद् दृक्ष्यस्यात्मनि चापि मां सहाहौ स्वांशकलया त्वदीर्येण महामुने त्वद्वीर्येण महामुने तव क्षेत्रे देवहूत्यां प्रणेष्ये तत्त्वसंहिताम्. Thank you, Bhatnaji. The Lord said, having come to know what was in your mind, I have already arranged that for which you have worshipped me well through discipline of the mind and senses. Worship offered to me by those who have solely fixed their mind on me, particularly by people like you, O Lord of created beings, can never go in vain. You know, Empress Swayambhuva, Manu, son of Brahma, who is celebrated for his righteous acts, rules over the earth, bounded by 7 oceans, having his seat in Brahmavarta, accompanied by his spouse, Queen Shatarupa, that royal sage who knows the secret of Dharma, will come to see you, O holy Brahmana, the day after tomorrow, and will give away his dark-eyed daughter who has attained the marriageable age, is possessed of a noble character and commendable virtues, and is on the lookout for a match to you who are in every way worthy of her, O Lord of created beings. Being just the type on which you have set your heart all these long years, that princess, O holy sage, will soon be yours and will serve you to your heart's content. She will bring forth 9 daughters out of the seed sown in her by you, and through the daughters sprung from your loins, sages like Marichi will duly beget children. And with your heart cleansed by properly carrying out my command and having resigned to me the fruit of all their acts, you will finally attain to me. Showing compassion to living beings in your married life, you will attain self-realization, and giving assurance of safety to all, you will perceive your own self as well as the universe identified in me and myself in you. Manifesting a part of my divine being through your wife Devahuti, along with your 9 daughters, O great sage, I shall instruct her in the system of philosophy known by the name of Sankhya, that deals with the ultimate principles or categories such as Prakriti Purusha, Ishvara, and so on.
श्रीभगवानुवाच विदित्वा तव चैत्यं मे पुरैव समयोजितत् यदर्थमात्मनियमैः त्वयैवाहं समर्चितः न वै जातुमृषैव स्यात् प्रजाध्यक्षमदर्हणं भवविधेष्वतितरां मयि सङ्गृभीतात्मना प्रजापतिसुतः सम्राट् मुनिर्विख्यातमङ्गलः Samrat, we know, na? Samrat is the king or emperor. So that Samrat, with that Sandhi, it has gone Samran over there. Okay. Prajapati Sutas Samran Munir Vikhyata Mangalaha Brahma Vartayo Divasan Shasti Saptarnavam Mahim Sacheha Viprarajarshihi Mahisha Shatarupaya Ayasyati Didrukshaswam Parashvo Dharma Kovidaha Atmajamasiта Pangim Vayashila Gunanvita Mrugayantim Patim Dasyatyanurupayate Prabho Samahitam te hridayam yatre mantarivatsaran satvam brahmandrapavadhuho kamamashu bhajishyati yata atmabhrutam viryam navadha prasavishyati virye tvadiye rushayah आधात्स्यन्त्यञ्जसात्मनः त्वं च सम्यगनुष्ठाय निदेशं मम उषत्तमः मयि तीर्थीकृताशेषक्रियार्थो मां प्रपत्स्यसे कृत्वा दयां च जीवेषु दत्त्वा चाभयमात्मवान् मय्यात्मानं सह जगत् द्रक्ष्यस्यात्मनि चापि मां सहाहं स्वांशकलया त्वद्वीर्येण महामुने तव क्षेत्रे देवहूत्यां प्रणेष्ये तत्त्वसंहिताम्. We'll pause over here. Next week we don't have a session. I've got something else coming up. On the following Friday, we will complete the chapter and try to complete the next chapter as well. But you all can please continue to read and then we meet again on the, not next Friday, but Friday after. Let's leave for daily data. By His grace, we have completed quite a lot. This is, I think, half an hour early is quite a good this that we are able to complete extra mantras from the Purana. Let's end today's session. Om Purnamadav Purnamidam Purnat Purnamudachyate Purnasya Purnamadadya Purnamevavashishyate Om Shanti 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 Harihi Om Shri Gurubhyo Namaha Harihi Om Shri Krishnarpanamastu Sada Sarvatra Govinda Nama Sankirtanam Govinda Govinda Narayana Akhila Guru Bhagavan Namaste. Everyone, see you all. Thank Okay, you. next week. Hari Om. Thank you. Hari Om. Hari Om. Thank you, Ashnaji. Thank you, Varshaji. Hari Om.